श्रीमदप्पणाचार्य कृत श्री राघवेन्द्र स्तोत्रम् श्री पूर्ण बोध गुरु तीर्थ पयोधि पारा कामरी माक्ष विषमाक्ष शिरस्पृशन्ति पूर्वोत्तरामित तरंग चरसुहंसा देवाली सेवित परांघ्रि पयोजलग्ना जीवेश भेद गुण पूर्ति जगत्सु सत्वा नीचोच्च भाव मुखनक्र गणैः समेता दुर्वाद्य जापति गिलै गुरु राघवेन्द्र वाग्देवता सरिदमुं विमली करोतु श्री राघवेन्द्र सकल प्रदाता स्वपादकञ्जद्वय भक्तिमद्भ्यः अगाद्रि संवेदन दृष्टि वज्रः क्षमा सुरेन्द्रोऽवतु मां सदायं श्रीराघवेन्द्रो हरिपादकञ्ज निषेवणाल्लब्धसमस्तसम्पत् देवस्वभावो दिविजद्रुमोऽयम् इष्टप्रदो मे सततं स भूयात् भव्यस्वरूपो भवदुःखतूला सङ्गाग्निचर्य सुखधैर्यशाली समस्तदुष्टग्रहनिग्रहेषु दुरत्ययोपप्लवसिन्धुसेतुः निरस्तदोषो निरवध्यवेषः प्रत्यर्थिमूकत्वनिदानभाषः विद्वत्परिज्ञेयमहाविशेषो वाग्वैखरी निश्चितभव्यशेषः सन्तानसम्पत्परिशुद्धभक्तिः विज्ञानवाग्देहसुपाटवादीन् दत्त्वा शरीरोत्थसमस्तदोषान् हत्वा सनो व्याद्गुरुराघवेन्द्र यत्पादोदकसञ्चयस्सुरनदीमुख्यापगासादिता सङ्ख्यानुत्तमपुण्यसङ्घविलसत्प्रख्यातपुण्यावहः दुस्तापत्रयनाशनो भुवि महावन्ध्यासुपुत्रप्रदो व्यङ्गस्वङ्गसमृद्धिदो ग्रहमहापापापहस्तं श्रये यत्पादकञ्जरजसा परिभूषिताङ्गा यत्पादपद्ममधुपायितमानसाये यत्पादपद्मपरिकीर्तन जीर्णवाचा सद्दर्शनं दुरितकाननदावभूतम् सर्वतन्त्रस्वतन्त्रोऽसौ श्रीमद्भमतवर्धनः विजयेन्द्रकराज्योऽथ सुदीन्द्रवरपुत्रकः श्रीराघवेन्द्रो यतिराट् गुरुर्वेश्याभयापहः ज्ञानभक्तिसुपुत्रायुः यशस्वीपुण्यवर्धनः प्रतिवादी जयस्वान्त भेदचिह्नादरो गुरुः सर्वविद्याप्रवीणोऽन्यो राघवेन्द्रान्न विद्यते अपरोक्षीकृतः श्रीशः समुपेक्षितभावजः अपेक्षितप्रदातान्यो राघवेन्द्रान्न विद्यते दयादाक्षिण्यवैराग्य वाक्पाटवमुखाङ्कितः शापानुग्रहशक्तोऽन्यो राघवेन्द्रान्न विद्यते अज्ञानविस्मृतिः प्रान्ति संशयापस्मृतिक्षयाः तन्द्राकम्पवचः कौञ्च्य मुखा ये चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः ॐ श्रीराघवेन्द्राय नमः इत्यष्टाक्षरमन्त्रतः जपिताद्भाविता नित्यम् इष्टार्थास्युर्न संशयः हन्तु नः कायजान् दोषान् आत्मात्मीयसमुद्भवान् सर्वानपि पुमर्दांश्च ददातु गुरुरात्मवित् इति कालत्रये नित्यम् प्रार्थनां यः करोति सः इहामुत्प्राप्त सर्वेष्टो मोदते नात्र संशयः अगम्यमहिमालोके राघवेन्द्रो महायशाः श्रीमद्भमतदुग्धाब्दि चन्द्रोऽवतु सदा नगः सर्वयात्राफलव्याप्ते यथाशक्तिप्रदक्षिणम् करोमि तव सिद्धस्य वृन्दावनगतं जलम् शिरसा धारयाम्यद्य सर्वतीर्थफलाप्तये सर्वाभीष्टार्थसिद्ध्यर्थम् नमस्कारं करोम्यहम् तव सङ्कीर्तनं वेद शास्त्रार्थज्ञानसिद्धये
संसारे क्षयसागरे प्रकृतितो गाधे सदा दुस्तरे सर्वावज्ञ जलग्रहैरनुपमैः कामादिभङ्गाकुले नानाविभ्रमदुर्भ्रमे मितभयस्तोमादिपेनोत्कटे दुःखोत्कृष्टविषये समुद्धर गुरो मामाग्नरूपं सदा राघवेन्द्रगुरुस्तोत्रं यः पठे भक्तिपूर्वकं तस्य कुष्ठादिरोगाणां निवृत्तिस्वरया भवेत् अन्धोऽपि दिव्यदृष्टिश्च देडमूकोऽपि वाक्पतिः पूर्णायुः पूर्णसम्पत्तिः स्तोत्रस्यास्य जपाद् भवेत् यः पिबेत् जलमेतेन स्तोत्रेणैवाभिमन्त्रितम् तस्य कुक्षिगता दोषाः सर्वे नश्यन्ति तत्क्षणात् यद्वृन्दावनमासाद्य पङ्गुः कञ्जोऽपि वाजनः स्तोत्रेणानेन यः कुर्यात् प्रदक्षिण नमस्कृतिः स जङ्घालो भवेदेव गुरुराजप्रसादतः सोमसूर्यपरागे च पुष्यार्कादिसमागमे योऽनुत्तममिदं स्तोत्रम् अष्टोत्तरशतं जपेत् भूतप्रेतपिशाचादी पीडा तस्य न जायते एतत्स्तोत्रं समुच्चार्य गुरुर्वृन्दावनान्तिके दीपसंयोजनाज्ञानं पुत्रलाभो भवेद्ध्रुवं परवादिजयो दिव्य ज्ञानभक्त्यादिवर्धनम् सर्वाभीष्टप्रवृत्तिस्य ज्ञात्रकार्यविचारणा राजचोरमहाव्याघ्र सर्पनक्रादिपीडनम् न जायते स्तोत्रस्य प्रभावान्नात्र संशयः यो भक्त्या गुरुराघवेन्द्रचरणद्वङ्गुं स्मरन् यः पठेत् स्तोत्रं दिव्यमिदं सदा नहि भवेतस्य सुखं किञ्चन किन्तिष्टार्थसमुत्तिरेव कमलानाथप्रसादोदयात् कीर्तिदिग्विदिता विभूतिरतुला साक्षी हया श्रोत्रही इति श्रीराघवेन्द्राय गुरुराजप्रसादतः कृतं स्तोत्रमिदं पुण्यं श्रीमद्भिर्यप्पणाभिधैः इति श्रीराघवेन्द्रस्तोत्रं सम्पूर्णम्।